श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं सप्तविंशत्यधिकशततमः सर्गः। श्रुत्वा तु परमानन्दं भरतः सत्यविक्रमः, हृष्टमाज्ञापयामास शत्रुघ्नं परवीरः। दैवतानि च सर्वाणि चैत्यानि नगरस्य च सुगन्धमालय माल्यैर्वादित्रैर अचिन्तु रचन्तु शुचयो नराः। मूता स्तुति पुराणाज्ञाः सर्वे वैतालिकास्तथा तथा सर्वे वादित्रकुशला गणिकाश्चैव सर्वशः। राजधारास्तथा मात्याः सैन्यासेनाङ्गनागणाः। ब्राह्मणाश्च स राजन्याः श्रेणीमुख्यास्तथा गणाः। अभिनिर्यान्तु रामस्य द्रष्टुं शिशिनिभं सुखमुखम्। भरतस्य वचः श्रुत्वा शत्रुघ्नः परवीरः। विष्टीरनेकसाहस्री चोदयामास भागशः। समीकुरुत निम्नानि विषमानि समानि च स्थानानि च निरस्यन्ताम् नन्दिग्रामादितः परम्। सिञ्चन्तु पृथिवीं कृत्स्नां हिमशीतेन वारिणा। ततोऽभ्यवकि अवकिरन् त्वन्ये लाजैः पुष्पैश्च सर्वतः। तमुच्छ्रितपताकास्तु रथ्याः पुरवरोत्तमे शोभयन्तु च वेश्मानि भूर्यस्मोदयनं प्रति। श्रग्धाममुक्तपुष्पैश्च सुवर्गैः पञ्चवर्णकैः राजमार्गमसंवादं किरन्तु शतशोरनराः। ततश्च तच्छासनं श्रुत्वा शत्रुघ्नस्य मुदान्विताः। दृष्टिर्यजन्तो विजयः सिद्धार्थकार्तकसाधकः सिद्धार्थश्चार्थसाधकः। अशोको मन्त्रपालश्च सुमन्त्रश्चापि निर्ययुः। मत्तैर्नागसहस्रैश्च सद्वजैः सुविभूषितैः। अपरे हेमकक्षाभिः सगजाभिः करेणुभिः निर्युयुतुरगाक्रान्ता रथैश्च सुमहारथाः। शक्त्युरुष्टिपाशहस्तानां सद्वजानां पताकिनां तुरगाणां सहस्रैश्च मुख्यैर्मुख्यतरान्वितैः। पदातीनां सहस्रैश्च वीरा परिवृतास्ययुः। ततो यानान्युपारूढा सर्वा दशरथस्त्रियः। कौसल्यां प्रमुखे कृत्वा सुमित्रां चापि निर्ययुः। कैकेया सहिता सर्वा नन्दिग्राममुपागमन्। द्विजाति मुख्यै धर्मात्मा श्रेणी मुख्यै सनैगमैः। पाल्यमोदकहस्तैश्च मन्त्रिभिर्भरतो हृतः। शङ्खभेरिनिनादैश्च बन्दिभिश्चाभिनन्दितः। आर्यपादौ गृहीत्वा तु शिरसा धर्मकोविदः। पाण्डुरं छत्रमादाय शुक्लमाल्योपशोभितं। शुक्ले च वालव्यजने राजार्ये हेमभूषिते। उपवास कृशोदीनश्चीरकृष्ण जिनाम्बरः। भ्रातृरागमनं श्रुत्वा तत्पूर्वं हर्षमागतः। प्रत्युद्ययोदत तदा रामं महात्मा सचिवैः सह। अश्वानां खरदशब्दैश्च रथनेमिस्त्वनेन च शङ्खदुन्दुभिनादेन सञ्चचालेव मेदिनी। गजानां ब्रह्मितैश्चापि शङ्खदुन्दुभि निस्वनैः। कृत्स्नं तु नगरं तत्तु नन्दिग्राममुपागमन्। समीक्ष्य भरतो वाक्यम् उवाच पवनात्मजम्।
कच्चिन्न खलु कार्यै कापेयी सेव्यते चलचित्तता नहि पश्यामि काकुत्स्थं राममार्यं परन्तपं कच्चिन्न चानुदृश्यन्ते कपय कामरूपिणः अतैव मुक्ते वचने हनुमानिदमब्रवीत् अर्थ्यं विज्ञापयन्नेव भरतं सत्यविश्रमम् यदा फलान् कुसुमितान् वृक्षान् प्राप्य मधुस्रवान् भरद्वाज प्रसादेन मत्तभ्रमरनादितान् तस्य चैव वरो दत्तो वासवेन परन्तप ससैन्यस्य दशादित्यं कृतं सर्वगुणान्वितं निःस्वन श्रूयते भीमः प्रहृष्टानां नौकसां मन्ये वानरसेना सा नदीं तरति गोमतीं रजो वर्षं समुद्भूतं पश्य सालवनं प्रति मन्ये सालवनं रम्यं लोलयन्ति प्लवङ्गमाः तथेदृश्यते दूराद्विमानं चन्द्रसन्निभं विमानं पुष्पकं दिव्यं मनसा ब्रह्मनिर्मितम् रावणं बान्धवैः सार्धं हत्वा लब्धं महात्मनाम् तरुणादित्यसङ्काशं विमानं रामवाहनं धनदस्य प्रसादेन दिव्यमेतन् मनोजवम् एतस्मिन् भ्रातरौ वीरौ वैदेह्या सह राघवौ सुग्रीवश्च महातेजा राक्षसश्च विभीषणः ततो समुद्भूतो निःस्वनो निवमस्पृशत् श्रीबालयुववृद्धानां रामोऽयमिति कीर्तिते रथकुञ्जरवाजिभ्यस्ते देवतीर्य महीं गताः तदृशुस्तं विमानस्थं नरा सोममि वाम्बरे प्राञ्जलिर्भरतो भूत्वा प्रहृष्टो राघवेन्मुखः राघवोन्मुखः यथार्थेनाद्यमा पाद्यातैस्त ततो राममपूजयन् मनसा ब्रह्मणा सृष्टे विमाने भरताग्रजः रराज पृथिदीर्घाक्षी तरुणादित्यसङ्काशं विमानं रामवाहनं धनदस्य प्रसादेन दिव्यमेतन्मनोजवम् एतस्मिन् भ्रातरो वीरौ वैदेह्या सह राघवौ सुग्रीवश्च महातेजा राक्षसश्च विभीषणः ततो हर्षसमुद्ध दूतो निःस्वनो निवमस्पृशत् श्रीबाल युववृद्धानां रामोऽयमिति कीर्तिते रथकुञ्जरवाजिष्यस्ते वर्तीयन्महीं गताः तदृशुस्तं विमानस्थं नरा सोममिवाम्बरे प्राञ्जलिर्भरतो भूत्वा प्रहृष्टो राघवोन्मुखः यथार्थेनाद्यपाद्यात्यैस्ततो राममपूजयत् मनसा ब्रह्मणा सृष्टे विमाने भरताग्रजः रराज पृथुदीर्घाक्षो वज्रपाणिरिमावरः रिवामरः ततो विमानग्रहतं भरतो भ्रातरं तदा भवन्दे प्रणतो रामं मेरुस्थमिव भास्करं ततो रामाभ्यनुज्ञातं तद्विमानमनुत्तमं हंसयुक्तं महावेगं निपपातमहीतलम् आरोपितो विमानं तद्भरतः सत्यविक्रमः राममासाद्य सुतितः पुनरेवाभ्य वादयत् तं समुत्थाय काकुत्स्थ चिरस्याक्षिप् क्षिपतं गतम् अङ्के भरतमारोप्य मुदितः परिषस्वजे ततो लक्ष्मणमासाद्य वैदेहीं च परन्तपः अभाव्यवादयन् प्रीतो भरतो नाम चाब्रवीत् सुग्रीवं केकयी पुत्रो जाम्बवन्तमताङ्गदम् मैन्दं च द्विविधं नीलं वृषभं चैव सस्वजे सुषेणं च नलं चैव गवाक्षं गन्धमादनं शरभं पनसं चैव परितः परिषस्वजे
ते कृत्वा मानुषं रूपं वानरकामरूपिणः कुशलं पर्यपृच्छस्ते प्रगृष्टा भरतं तदा अता ब्रवीत् राजपुत्रः सुग्रीवं वानरर्षभं परिष्वज्य महातेज भरतो धर्मिनां वरः तमस्माकं चतुर्नां वै भ्राता सुग्रीव पञ्चमः सौहृदा जायते मित्रम् अपकारो अरिलक्षणं विभीषणं च भरत सान्त्व वाक्यम् अथाब्रवीत् दिष्ट्या त्वया सहायेन कृतं कर्म सुदुष्करं शत्रुघ्नश्च तदा रामम् अभिवाद्य स लक्ष्मणं सीतायाश्चरणौ वीरो विनयादभ्यवादयत् रामो मातरमासाद्य विवर्णां शोककर्षितां जग्राह प्रणतपादो मनोपमातुः प्रहर्षयन् अभिवाद्य सुमित्रां च कैकेयीं च यशस्विनीं समातृश्च ततः सर्वा पुरोहितमुपागमत् स्वागतं ते महाबाहो कौसल्यानन्दवर्धनः इति प्राञ्जलयः सर्वे नागराज राममब्रुवन् तान्यञ्जलिसहस्राणि प्रगृहीतानि वा नागरैः व्याकोशानिव पद्मानि ददर्श भरताग्रजः पादुके ते तु रामस्य गृहीत्वा भरतः स्वयं चरणाभ्यां नरेन्द्रस्य योजयामास धर्मवित् अब्रवीत् तदा रामं भरतस्य कृताञ्जलिः सकृताञ्जलिः एतत्ते सकलं राज्यं न्यासं निर्यातितं मया अद्य जन्म कृतार्थं मे संवृत्तश्च मनोरथः यत्त्वां पश्यामि राजानम् अयोध्यां पुनरागतम् अवेक्षतां भवान् कोशं कोष्ठागारं गृहं बलम् भवतस्तेजसा सर्वं कृतं दशगुणं मया तथा ब्रुवाणं भरतं दृष्ट्वा तं भ्रातृवत्सलं मुमुचुर्वानरा बाष्पं राक्षसश्च विभीषणः ततः प्रहर्षाद् भरतम् अङ्कमारोप्य राघवः ययौ तेन विमानेन ससैन्यो भरताश्रमम् भरताश्रममासाद्य ससैन्यो राघवस्तदा अवतीर्य विमानाग्र अधवत्तस्ते महीतले अब्रवीतु तदा राम स तद्विमानमनुत्तमं सह वै श्रवणं देवम् अनुजानामि गम्यतां ततो रामाभ्यनुज्ञातं तद्विमानमनुत्तमम् उत्तरां दिशमुद्दिश्य जगामदनजादालयम् विमानं पुष्पकं दिव्यं सङ्गृहीतं तु रक्षसा अगमद्धनदं वेगात् रामम वाक्यप्रचोदितं पुरोहितस्त्यात्मसखस्य राघवो स्वस्य राघवो बृहस्पते शक्र इवापराधिप निपीड्य पादौ पृथगासने शुभे सदैव तेनोपविवेश वीर्यवान् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 27 अधिक शततमः सर्गः।